श्रीमद्वाल्मीकिरामायणं बालकाण्डं पञ्चत्रिंशः सर्गः विश्वामित्ररामसंवादः रामस्य गङ्गामूलोत्पत्तिश्रवणे च विश्वामित्रकृतगङ्गोमोत्पत्तिवर्णनञ्च रात्रि रात्रिशेषंत शोनाकूल महर्षिभिः निशायां सुप्रभाता विश्वाम्यषत सुप्रभाता निशाराम पूर्वा संध्या प्रवर्त गमनाया भिरोचय तच्छ्रुत्वावचनं तस्य कृतपूर्वाह्नि कक्रियः गमनं रोचयामास वाक्यं चेदमुवाचः अयं शोनः शुभजलो गाधः पुलिन मण्डितः कतरेण पता ब्रह्मन् सन्तरिष्यामहे वयम् एवमुक्तस्तु रामेण विश्वामित्रो ब्रवीदिदम् एष पन्ताय मयोद्दिष्टो येन यान्ति महर्षयः एवमुक्ता एवमुक्त्वा महर्षयो विश्वामित्रेण धीमता

भूवुर्मुनयः सर्वे मुदिता स राघवाः तस्या स्थिरे तदा सर्वे चक्रुर्वासपरिग्रहम् ततस्नात्वा पथा न्यायं यथा न्यायम् सन्तर्प्य पितृदेवताः ततस्नात्वा यथा न्यायं सन्तर्प्य पितृदेवताः हुत्वा चैवाह्निकोत्राणि प्राश्य च वध वद्ध वद्ध विहि विविषु तीरे शुभा मुदित मनसाः विश्वामित्रं महात्मानं परिवार्य समंततः विष्टिताशयथा न्यायं राघव औचयथारहतः संप्रहृष्टमन रामो विश्वामित्रमतः भवीत मुदितै मुनिशार्दूलैः प्रशस्तकुशिकात्मजः निद्रामुपागमश्रीमान् अस्तगन् अस्तङ्गतैवांशुमान् रामोऽपि महसौमित्रिः किञ्चिदागत विस्मयः प्रशस्य मुनिशार्दूलं निद्रां समुपसेवते इत्याशे श्रीमद् रामायणे वाल्मीकि ये आदि काव्ये बालकांडे चतुस्त्रिंशः सर्गः